अहम हरे तव पादैकमूलं दासानुदासो भविता स्मृभूयः मनः स्मरेत सुपतेर्गुणास्ते गृणीत वाक्कर्म करोतु कायः। श्री विश्वनाथो विजयतेतराम्। अद्य पुनः अहं वैयाकरणसिद्धान्तकौमुद्याः प्रथमभागस्य अध्यापनार्थमत्र संस्कृतं भारतम् इति नामाख्ये समूहे समुपस्थितोऽस्मि। तत्र अस्य समूहस्य ये संस्थापकाः सन्ति तेषां पुनः आभारं प्रकटयामि। एवञ्च अत्र ये समुपस्थिताः सन्ति श्रोतारः, जिज्ञासवः, विद्वांसः, तेषां समेषां स्वागतं व्याहरामि। भवन्तः जानन्ति एव वैयाकरणसिद्धान्तकौमुद्याः प्रथमभागस्य अध्ययनम् अधुना प्रचलति। तत्र प्रथमं मुनित्रयं नमस्कृत्य तदुक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति एवं रीत्या यत् मङ्गलाचरणं वर्तते श्रीमता दीक्षितमहोदयेन यत् कृतं वर्तते तदुपरि अधुना विचारः प्रचलति। तत्रापि वैयाकरणसिद्धान्त मुनित्रयं नमस्कृत्य इत्यत्रोपरि विचारः प्रचलति। तत्र भवन्तः सर्वे जानन्तु यत् श्रीमान् मदन मोहन झा महोदयाः श्रीमन्तः ते एकम् ऐप् निर्माणं कृतं वर्तते। संस्कृत परीक्षणं, स्वयं परीक्षणम् इत्यादि नामाख्यं। तत् सर्वेपि स्वीकुर्वन्तु। तेन माध्यमेन स्वपरीक्षणं कर्तुं शक्नुवन्ति, आत्मनः परीक्षणं कर्तुं शक्नुवन्ति। तेन ज्ञानं भविष्यति यत् अहं कियत् मम पार्श्वे ज्ञानं वर्तते, कियत् ज्ञानवान् अहम् इति अवश्यमेव तेन माध्यमेन ज्ञानं भविष्यति। तद् बहु उपकारकं वर्तते। अतः अस्य कृतेपि तेषां परम पूज्यानां मदन मोहन झा महाभागानाम् अहम् आभारं प्रकटयामि, धन्यवादं विज्ञापयामि यत् संस्कृताय एतत्तु बहु उपकारकं वर्तते। अस्तु, तावत् अधुना मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च अत्र मुनित्रयम् मुनित्रयं नमस्कृत्य इत्यत्रोपरि विचारः प्रचलति। तत्र पञ्चमपाठाः सञ्जाताः, अधुना षष्ठमपाठः प्रचलति। तत्र अतिसंक्षेपेण मया तत्र प्रतिपादिताः विषयाः। तत्र मुनित्रयम् इत्यत्र मुनित्रयशब्दस्य को अर्थः, कथं च तत्र समुदायार्थः कः, कथं च तस्य सिद्धिः भवति, कथं समासः भवति, कथं च मुनित्रयम् इत्यत्र द्वितीया विभक्ति भवति, चतुर्थी न भवति, षष्ठी न भवति इत्यादि सर्वं मया अतिसंक्षेपेण प्रतिपादितं वर्तते। अयं च विषयः अवश्यमेव ज्ञातव्याः संस्कृत जिज्ञासूनां, संस्कृत छात्राणां। यतोहि एतत् यदि न ज्ञायते चेत् तर्हि व्युत्पत्तिरेव नागमिष्यति, शास्त्रेषु प्रवृत्तिरेव न भविष्यति। तस्मात् एतत् सर्वं तु अवश्यमेव ज्ञातव्यमेव वर्तते। तस्मात् अवश्यमेव तत् जानन्तु, पठन्तु, चिन्तनं कुर्वन्तु, इतोप्यधिकं वा कुर्वन्तु, किन्तु एतत्तु अवश्यमेव करणीयमेव। अतः अतिसंक्षेपेण एतद् मया पञ्चमपाठरूपेण सर्वं प्रतिपादितं वर्तते। अधुना षष्ठं पाठः वर्तते। तत्र विचारः प्रचलति। मुनित्रयं नमस्कृत्य इत्यत्र मया प्रतिपादितं किं यत् मुनित्रयम् इत्यत्र द्वितीया विभक्ति एव भवति, षष्ठी विभक्ति न भवति, नापि चतुर्थी विभक्ति भवति। यतोहि उपदिविभक्तेः कार्यविभक्तिर्वलीयसी। अतः किं न का नाम उपदिविभक्तिः, का नाम कारकविभक्तिरिचेत् क्रियाकारक भाव संबंधेतर संबंध प्रतिपादिका विभक्ति उपविभक्ति, क्रियाकारक भाव संबंध प्रतिपादिका विभक्ति कारक विभक्ति, अथवा क्रिया जनकत्वार्थक विभक्ति कारक विभक्ति
यदि एवम् उच्यते तर्हि अतिव्याप्तिदोषः आगच्छति। यतोहि मातुस्मरति इत्यादि स्थलेषु तत्र क्रियाजनकत्वं षष्ठी विभक्तौ अपि वर्तते। अतः षष्ठी विभक्तिः अपि कारकविभक्तिर्भविष्यति। किन्तु षष्ठी विभक्तेः शेषे षष्ठी इति सूत्रेण विशेषरूपेण जानन्तु यत् षष्ठी शेषे इति सूत्रेण विधीयमाना या षष्ठी वर्तते तस्याः कारकविभक्तित्वेन कुत्रापि व्यवहारः नास्ति। करति कर्मणोः कृति इत्यादि सूत्रेण च विधीयमाना या षष्ठी वर्तते तस्याः तु कारकविभक्तित्वेनापि व्यवहारः भवति। किन्तु शेषे षष्ठी इति सूत्रेण विधीयमाना या षष्ठी वर्तते तस्याः कारकविभक्तित्वेन कुत्रापि व्यवहारः नास्ति। तस्मात् तत्र लक्षणं गच्छति चेत् अतिव्याप्तिदोषः भवति। अतः तत्रापि लक्षणं वक्तव्यं भो क्रियाजनकत्वमात्रार्थक विभक्तित्वं कारकविभक्तित्वं क्रियाजनकत्वमात्रार्थक विभक्तित्वं कारकविभक्तित्वम् इति। तत्र क्रियाजनकत्वमात्रार्थक विभक्तित्वं शेषे षष्ठी इति सूत्रेण विधीयमाना या षष्ठी वर्तते तस्यां नास्ति। यतोहि मातुस्मरति इत्यत्र यद्यपि क्रियाजनकत्वं तत्र वर्तते किन्तु राज्ञः पुरुषः इत्यत्र राजपदोत्तरा या षष्ठी विभक्तिः वर्तते तत्र स्वस्वामिभाव संबन्धरूपार्थस्य प्रतिपादिका वर्तते न तु क्रियाजनिका वर्तते। अतः क्रियाजनकत्वमात्रार्थक विभक्तिः प्रतिपादिका विभक्तिः शेषे षष्ठी इति सूत्रेण विधीयमाना षष्ठी नास्ति। अपि तु स्वस्वामिभावादिरूपार्थ प्रतिपादिकापि वर्तते। क्रियाजनकत्वमात्रार्थक विभक्तिः द्वितीयादयः विभक्तयः एव भवन्ति। यतोहि ताः एव विभक्तयः किं कुर्वन्ति क्रियाजनकत्वमात्रार्थक प्रतिपादिकाः भवन्ति। यतोहि ताः विभक्तयः सर्वत्रैव क्रियाजनकत्वरूपार्थमेव प्रतिपादयन्ति न तु क्रियाकारकभावरूप सम्बन्धार्थमेव प्रतिपादयन्ति न कुत्रापि तादृशार्थं व्यभिचरन्ति। तस्मात् ताः एव द्वितीयादयः विभक्तयः एव कारकविभक्तित्वेन व्यवह्रियते शास्त्रे न तु षष्ठी विभक्तेरपि व्यवहारः भवति। अथवा तत्र क्रियाजनकत्वेन विवक्षिता या विभक्ति भवति सा विभक्ति कारकविभक्ति इति धिया तत्र किमस्ति कारकविभक्तिः शेषे षष्ठी इति सूत्रेण विधीयमाना या षष्ठी वर्तते सा कारकविभक्तित्वेन विवक्षिता नास्ति। तस्मात् सा षष्ठी शेषे इति सूत्रेण विधीयमाना षष्ठी विभक्तिः कारकविभक्तिः न भवति इति। अपि च अथवा तत्र कारकविभक्तेः किं लक्षणम् इति चेत् इतोपि दत्तं वर्तते क्रियाजनकत्वसमानाधिकरण कर्त्रादि षट्कार्यतमत्वं कारकविभक्तित्वम् इति। क्रियाजनकत्वसमानाधिकरण कर्त्रादि षट्कार्यतमत्वं कारकविभक्तित्वम्। अतः तत्र एतत्तु शेषे षष्ठी इति सूत्रेण विधीयमाना या षष्ठी वर्तते तस्यां नास्ति। तस्मात् न भवति अतिव्याप्तिरूपो दोषः। अतः कारकविभक्तेः किं लक्षणं का च उत्पत्तिविभक्तिः वर्तते इति सर्वोऽपि विचारः सञ्जातः वर्तते। तत्र केनचित् पृष्टः तस्य उत्तरं ददामि। तत्र केनचित् पृष्टः किसी ने पूछा कि मुनित्रयं नमस्कृत्य यहाँ पर नमस्कृत्य लवंत तदादि है, अतः क्या होना चाहिए मुनित्रयं में लवलोपे कर्मण्य अधिकरण एक वार्तिक है। लवलोपे कर्मण्य अधिकरण इस वार्तिक के द्वारा मुनित्रयं में क्या होना चाहिए पंचमी विभक्ति होना चाहिए, क्यों नहीं हुई? तो उनके लिए मैं बता रहा हूँ कि नाम तु तस्य स्मरणे नास्ति किन्तु तस्य तेषां कृते वदामि नास्ति भो। तत्र प्रथमं जिज्ञासा तदा करणीया सूत्रस्य वार्तिकस्य च प्रथमम् अर्थः विज्ञातव्यः, अनन्तरं तत्र संघटनं करणीयं। यदि चेत् गच्छति लक्षणं चेत् दोषः दातव्यः, शङ्का करणीया। यदि तस्य तत् न प्रवर्तते तस्य प्रवृत्तिरेव न भवति तर्हि शङ्का तु वृथैव भवति। अतः प्रथमं शङ्कायाः पूर्वं सूत्रार्थः अथवा वार्तिकार्थः प्रथमं ज्ञातव्यः, तदनन्तरं तत्र शङ्का करणीया। अत्र पश्यन्तु लवलोपे कर्मणि अधिकरणे अस्य प्रवृत्तिः भवितुम् अर्हति न वा? प्रवृत्तिः अत्र तस्य वार्तिकस्य प्राप्तिरस्ति नास्ति वा? तर्हि वदामि नास्ति। यतोहि लवलोपे कर्मणि अधिकरणे अस्य वार्तिकस्य को अर्थः इति प्रथमं विज्ञातव्यः,
तर्हि लवलोपे कर्मण इति करणे इति वार्तिकस्य अर्थः वर्तते लेवन्तदादि अप्रयोगे लोपे इत्यस्य अप्रयोगे अनुच्चारणे तस्य उच्चारण अनुच्चारणे इत्यर्थः भवति। तस्य उच्चारण अविषयीभूते यदा भवति अविषयीभूतः यदा भवति तदैव किं भवति। अतः तस्य अर्थः ज्ञातव्यः। लेवन्त तदादि कर्म को अनुच्चारणे सति अप्रयोगे सति किं भवति। ल्यप् प्रकृति उपस्थाप्य क्रिया निरूपितानुक्त कर्तृत्व अधिकरणत्व इत्येतदन्यतरत्ववदर्थवाचिकात् प्रातिपदिकात् कर्मणि अधिकरणे च पंचमी विभक्तिः भवति इति सामान्यः तस्य वार्तिकस्य अर्थः भवति। अत्र पश्यन्तु कुत्र मुनित्रयं यथा तत्रैव उदाहरणमपि दत्तं वर्तते। यथा प्रासादात् प्रेक्ष्यते आसनात् प्रेक्ष्यते इत्यत्र किमस्ति पश्यन्तु। ल्यवन्त तदादेः उच्चारणं नास्ति, ल्यवन्त तदादेः अप्रयोगः वर्तते, ल्यवन्त तदादेः अनुच्चारणं वर्तते। अतः किमस्ति यत् ल्यवन्त तदादि का वर्तते आरुह्य इति। यतो प्रासादम् आरुह्य प्रेक्ष्यते इत्यर्थः प्रासादात् प्रेक्ष्यते इत्यस्य अर्थः भवति प्रासादम् आरुह्य प्रेक्ष्यते इत्यर्थः। आसनम् आरुह्य प्रेक्ष्यते इत्यर्थः। तर्हि तत्र किमस्ति आरुह्य इति लेवन्त तदादि आरुह्य इति लेवन्त तदादि वर्तते। आरुह्य ये क्या है लेवन्त तदादि है और इसका क्या नहीं है वहाँ प्रयोग नहीं है, उच्चारण नहीं है, अनुच्चारण है। अतः लेवन्त तदादेः उच्चारण नास्ति, लेवन्त तदादेः अनुच्चारणं वर्तते। अतः लेवन्त तदादेः माने लेवन्त तदादि अप्रयोगे सति किं भवति ल्यप् प्रकृति उपस्थाप ल्यप् प्रत्ययः तत्र आरुह्य इत्यत्र ल्यप् प्रत्ययः वर्तते। तत् प्रकृति या धातु रूहि इत्यादि धातु वर्तते। तत् प्रकृति उपस्थाप्य या क्रिया तादृश क्रिया निरूपिता अनुक्त कर्मत्व विशिष्ट अर्थः कः भवति प्रासादिति। अतः तस्मात् तत्र तदर्थ प्रतिपादकात् प्रसाद इति प्रातिपदिकात् भवति पंचमी विभक्तिः। अतः प्रसादात् प्रेक्ष्यते आसनात् प्रेक्ष्यते इत्यादि प्रयोगाः भवन्ति। किन्तु अत्र पश्यन्ति भो मुनित्रयं नमस्कृत्य इत्यत्र तथा अस्ति वा नास्ति। यतो हि लेवन्त तदादिः का वर्तते नमस्कृत्य इति। तस्य तु प्रयोगः एव वर्तते, तस्य अप्रयोगः नास्ति। अतः अत्र किमस्ति तस्य प्राप्तिः नास्ति। यतो हि यत्र लेवन्त तदादेः अनुच्चारणं भवति अप्रयोगः भवति तत्र च लुप्यमानार्थतया अप्रयोगतया तदर्थस्य प्रतीतिः यदा भवति तदैव तस्य प्राप्तिः भवति। अत्र तथा नास्ति, अतः न भवति। अग्रे च मुनित्रयं नमस्कृत्य तदुक्तिः अग्रे च अतः मुनित्रयं नमस्कृत्य इत्यत्र संक्षेपेण विचारः सञ्जातः वर्तते। अधुना तदुक्तिः परिभाव्य च अग्रे गच्छामः, अग्रे विचारं कुर्मः। तत्र तदुक्तिः परिभाव्य च इत्यत्रोपरि विचारः क्रियते। तदुक्तिः परिभाव्य च अत्र पश्यन्तु। प्रथमं तदुक्तिः इति शब्दं संगृह्य विचारं कुर्मः। तत्र तदुक्तिः शब्दे किमस्ति तत्र घटकतया प्रविष्टाः शब्दः तत्र शब्दः वर्तते। एकस्तावत् तत्शब्दः अपरस्तावत् उक्तिः इति शब्दः। अतः शब्दद्वयं वर्तते, एकः तत्शब्दः अपरश्च उक्तिः इति शब्दः। तत्र तत्शब्दस्य को अर्थः उक्तिः इति शब्दस्य को अर्थः कथञ्च निष्पद्यते। पुनः तदुक्तिः इत्यत्र समासः समस्तमस्ति असमस्तं वा समस्तमस्ति तर्हि कः समासः का च विभक्तिः भवति केन च समासः भवति। तत्शब्दस्य च को अर्थः उक्तिशब्दस्य को अर्थः तदा किं भवति सम्पूर्णस्य तदुक्तिः इति शब्दस्य पुनः तदुक्तिः इति किं वर्तते कर्म वर्तते, किं क्रिया वर्तते, कौन सी क्रिया है यत् क्रिया निरूपितम् अत्र कर्मत्वं तिष्ठति। अतः एतत् सर्वं विज्ञातव्यः। तर्हि एतत् सर्वं विचारे सत्येव किं भवति तदुक्तिः इति सम्पूर्णस्य पदस्य अर्थः कः
तस्मात् बोधः कः भवति इति ज्ञानं कर्तुं शक्यते। यतो हि नियमः वर्तते घटितबुद्धौ घटकज्ञानं कारणं भवति। अतः अत्र घटकतया प्रविष्टाः ये पदार्थाः सन्ति तेषां ज्ञानं तु आवश्यकमेव वर्तते। अतः तत्र प्रथमं क्रमेण विचारः भविष्यति। तत्र तत्शब्दः तदुक्तिः इत्यत्र उक्तिः शब्दं तु जानन्ति एव। उक्तिः इत्यत्र किमस्ति? वचि परिभाषणे अस्मात् धातोः स्त्रियाम् अक्तिनित्यनेन अक्तिन् प्रत्ययः भवति। अतः वचनम् उक्तिः। भावे अक्तिन् प्रत्ययः कस्मिन् अर्थे आगच्छति? भावे अर्थे आगच्छति। अतः उक्तिः इति सिद्ध्यति। सम्प्रसारणादि कृते सति उक्तिः इति पदं सिद्ध्यति। तत्र उक्तिः शब्दस्य अर्थः अस्ति वचनम्। वचनम् उक्तिः है कि नहीं? उक्तयः वचनानि। तदुक्ति शब्द से विग्रह क्रियते तेषाम उक्तयः। तो तेषाम उक्तयः, ये तो ही वचनों का आगे जो भी है विचार अथवा तिरस्कृत्य आगे बताएंगे अभी। विचारः भविष्यति अग्रे किमस्ति। तो तदुक्तयः माने उनके उक्तियों को विचार करके, तो वचन बहुत सारे वचनों को विचार करके न कि एक को। अतः उक्तयः इति भवति बहुवचनं भवति। अतः उक्तयः वचनानि। समझे कि नहीं? उक्तिः वचनम और उक्तयः वचनानि। ये तो उक्ति शब्द का अर्थ होता है। उक्ति माने वचन। अब आगे तत्शब्द को देखते हैं। तदुक्ति में उक्ति शब्द का अर्थ, उक्ति शब्द से अर्थः तो संजातः। उक्ति इत्यस्य अर्थः वर्तते वचन, किंतु तत्शब्दस्य को अर्थः तर्हि अधिसामान्यतया वदामि यत् तत्शब्दः ज्ञातव्यः अर्थद्वयस्य बोधकः भवति। तत्शब्दः पूर्वपरामर्शकः अपि भवति, तत्शब्दः बुद्धिस्थपरामर्शकः अपि भवति। तत्शब्दः पूर्वपरामर्शकः अपि भवति, तत्शब्दः बुद्धिस्थपरामर्शकः अपि भवति। यदा तत्शब्द जो है बुद्धिस्थ का परामर्शक भी होता है, बोधक होता है, और तत्शब्द पूर्व का भी परामर्शक होता है, बोधक होता है। तो देखिए यहाँ तत्शब्द, अब ये जब बुद्धिस्त का परामर्शक होगा तो तत्शब्द का कुछ दूसरा अर्थ होगा, और जब तत्शब्द पूर्व का परामर्शक होगा तो तत्शब्द का दूसरा अर्थ होगा। तत्शब्द के जानिए दो अर्थ होते हैं, ये जान लीजिए। तत्शब्द के कितने अर्थ होते हैं? दो अर्थ होते हैं। ये तो निश्चितम वर्तते एतत् कि तत्शब्दस्य अर्थद्वयं भवति। एकः अर्थः कः? मुनित्रयम् इति भवति। तत्शब्द का क्या अर्थ होता है? एक मुनित्रय अर्थ होता है। दूसरा क्या अर्थ होता है? प्राचीनाचार्य। प्राचीनाचार्य पदेन रामचंद्राचार्यस्य ग्रहणमपि कर्तुं शक्नुवन्ति, प्राचीनाचार्य पदेन जयादित्य वामनादीनामपि ग्रहणं कर्तुं शक्नुवन्ति। अतः प्राचीनाचार्याः तस्य अर्थाः भवन्ति तत्शब्दस्य। तस्मात् तत्शब्द के दो अर्थ, एक तो प्राचीनाचार्य और एक है तत्शब्द का अर्थ मुनित्रय। ये दो अर्थ हुए किसके? तत्शब्द के। अब कोई पूछे कश्चित् वदति भो वदतु कथम इति अर्थद्वये कैसे हो गए? कथम अर्थद्वयः भवन्ति? तर्हि वक्तव्यं भो किमस्ति? तत्शब्द जब क्या होगा? पूर्व का परामर्शक होगा, तो पूर्व में क्या होगा? तब तत्शब्द का अर्थ मुनित्रय होगा। क्यों? क्योंकि पूर्वम किमस्ति? मुनित्रयं नमस्कृत्य तदुक्ति। तो पूर्वम किमस्ति? मुनित्रय वर्तते। अतः मुनित्रय एव किम गृह्यते? तत्शब्देन गृह्यते। अतः तत्शब्दस्य अर्थः किमस्ति? मुनित्रय इति संजातः। यदा किं क्रियते? तत्शब्दः पूर्वपरामर्शकः भवति। अतः तदा कः अर्थः भवति? तेषाम् इत्युक्ते तेषां मुनित्रयाणाम्। उक्तयः माने वचनानि। उस समय परिभाव्य शब्द के भी दो अर्थ अभी बताएंगे आगे कि कथम, कैसे परिभाव्य शब्द के अर्थ दो कैसे हो जा रहे हैं। अरे एक शब्द है उसके अर्थ दो कैसे हो जा रहे हैं, तो उसका बताएंगे आप। परिभाव्य में परिपूर्व भू धातु है, कैसे उसका अर्थ दो अर्थ संभव, तो ये सब आपको बताएंगे। तो अभी फिलहाल क्या है? परिभाव्य के दो अर्थ हैं, ये भी जानिए। जैसे तत्शब्द के कितने अर्थ हुए? दो अर्थ हुए। उसमें हेतु भी बता दिया मैं, क्योंकि पूर्व परामर्शक है और बुद्धिस्थ परामर्शक। जब पूर्व परामर्शक होगा तब क्या होगा? तत्शब्द का अर्थ मुनित्रय होगा। तेषाम उक्तयः वचनानि परिभाव्य। उस समय परिभाव्य शब्द का अर्थ रहेगा विचार। अतः क्या अर्थ हो जाएगा पूरे का?
तेषां मुनित्रयाणाम् उक्तयः वचनानि परिभाव्य विचार्य इति मुनि तदुक्ति परिभाव्य इत्यस्य अर्थः भविष्यति, है कि नहीं? कि मुनित्रयों के जो उक्ति है मतलब वचन हैं उनको परिभाव्य माने विचार करके मैं भट्टोजी दीक्षित इस वैयाकरण सिद्धांत नामक ग्रंथ की रचना करने जा रहा हूं। इस तरह से मुनि तत्शब्द का अर्थ क्या होगा? जब पूर्व का परामर्शक होगा तब तो ये अर्थ होगा, और जब बुद्धिस्त का होगा तो कौन होंगे? उसका अर्थ क्या रहेगा? तत्शब्द का प्राचीनाचार्य। क्यों रहेगा? क्योंकि दीक्षित महोदय क्यों बुद्धिस्त? जब बुद्धिस्त परामर्शक होगा, बुद्धिस्त का बोधक होगा, यदा तत्शब्दस्य बुद्धि विषयत्वोपलक्षित वक्तृ जिज्ञासित तत्तद्धर्मावच्छिन्ने शक्तिः स्वीक्रियते तदा तत्शब्दस्य अर्थः भवति प्राचीनाचार्य। कथं भवति भो? तो ज्ञातव्यः भो किमस्ति? उस समय क्यों तत्शब्द का अर्थ क्या होगा? प्राचीनाचार्य होगा। तो इसलिए होगा क्योंकि मुनि जब भट्टोजी ने लिख रहे थे ये वैयाकरण सिद्धांत कौमुदी को लिखने के लिए प्रवृत्त हुए। तो क्यों प्रवृत्त हुए? इसका कारण जानिए। क्योंकि इसके पहले ही क्या थी? रामचंद्राचार्य द्वारा कृत प्रक्रिया कौमुदी थी। इस वैयाकरण सिद्धांत कौमुदी नामक ग्रंथ के पहले ही क्या थी? काशिका थी, जयादित्य वामनाधिकृत काशिका वृत्ति थी। तो फिर क्यों ये प्रवृत्त हो गए? उन्हीं से क्या हो जाता? वैयाकरण के जो तत्व हैं, सिद्धांत हैं, उन अर्थों का ज्ञान हो ही जाता। किमर्थम? वैयाकरण सिद्धांत कौमुदी नामक ग्रंथस्य लेखने एतेषां प्रवृत्तिः संजाता इति विचारणीया। तर्हि इति विचारणायां तत्र निश्चितं भवति भो किमस्ति? इसलिए वो प्रवृत्त हुए क्योंकि कुछ नया लिखना चाहता। कब करना? कोई क्यों कुछ बोलता है, कहता है? क्योंकि कुछ नया करना चाहता है, कुछ नया कुछ बताना चाहता है, इसलिए कुछ वो उसी के आगे कुछ प्रवृत्त होता है, बोलना चाहता है। अतः दीक्षित महोदय भी कुछ उनमें जो था वो वैयाकरण के तत्व नहीं थे, खंडित पदार्थ थे। अतः वो क्या बताना चाहते हैं? उनका जो मत था उसको प्राचीनाचार्यों का तिरस्कार से मतलब है कि तेषां यत् मतम आसीत् तम तिरस्कृत, है कि नहीं? प्राचीनाचार्यों का क्या तिरस्कार करके? प्राचीनाचार्यों का मत तिरस्कार किया, तद्वारा यद्यपि क्या हुए वो भी तिरस्कृत हुए। क्योंकि किसी का यदि विचार तिरस्कृत होता है तो विचार द्वारा वो व्यक्ति भी तिरस्कृत हो जाता है। इति लोके दृश्यते नहीं लोकात् भिद्यते शास्त्र। शास्त्र जो होता है वो लोक से भिन्न नहीं होता है, लोक रूप होता है। लोके यद् व्यवहृतं भवति यद् आचरितं भवति तदैव सर्वं शास्त्रेष्वपि भवति। अतः नहीं लोकात् भिद्यते शास्त्रम्। तर्हि किमस्ति? पश्यन्तु। तो तत्शब्दः तो दीक्षित महोदय क्यों प्रवृत्त हुए इस वैयाकरण सिद्धांत कौमुदी नामक ग्रंथ को लिखने में? तो इसीलिए प्रवृत्त हुए क्योंकि वो कुछ अलग लिखना चाहते हैं। उनका जो मत था वो ठीक नहीं था, उसको तिरस्कृत करके कुछ अतिरिक्त लिखना चाहते हैं, कुछ अतिरिक्त बताना चाहते हैं। वैयाकरणों का जो सिद्धांत है, तत्व है, उसको बताना चाह रहे हैं। और ये चीज आप देखने को बहुत सारा पाएंगे, जब विचार करेंगे तो बहुत पाएंगे। जैसे द्वितीय श्रितातीत प्रतीतगतात्यस्त प्राप्तापन्ने, इसकी वृत्ति लिखा है प्रक्रिया कौमुदी कारणे श्रितादिभिर्वा समस्यते, ऐसी वृत्ति लिखा। द्वितीयांतम श्रितादिभिर्वा समस्यते, ऐसा किया। लेकिन दीक्षित महोदय ने सुपा की अनुवृत्ति नहीं करते हैं। वो सुपा की अनुवृत्ति प्राचीनाचार्य नहीं करते, रामचंद्राचार्य जी ने नहीं किया, लेकिन श्रीमान दीक्षित महोदय ने किया। उन्होंने वृत्ति क्या लिखा है? द्वितीयांतम श्रितादि प्रकृतिकै सुबंतैः सहवा समस्यते, सुबंतैः कहा, अतः सुपा की अनुवृत्ति किया और उन्होंने नहीं किया। इत्यादि सब का क्या किया? नाना प्रकार से खंडन किया, नाना प्रकार से उसको उल्लेख किया, बताया कि नहीं वैयाकरणस्य तत्त्वम् एतद् वर्तते। एवमेव स्त्रियापुंवद् भाषित पुंस्कादनुं सूत्रे केचित् पदेन माधवोक्त केचित् इत्यस्य खंडनं कृतम्।
इस तरह से बहुधा क्या किया उन्होंने, खंडन किया है। जब आप लोग पढ़ेंगे, विचार करेंगे तो बहुत सारा है। अतः किमस्ति, तो इस तरह से वो कुछ अतिरिक्त लिखना चाहते हैं, कुछ अतिरिक्त बताना चाहते हैं। इसीलिए तत्शब्द का, इसीलिए बुद्धि में उनके कौन था, किससे अतिरिक्त बताना चाहते हैं, जो प्राचीनाचार्य हैं उनके मत से कुछ अतिरिक्त बताना चाहते हैं। इसीलिए क्या किया, अब उनके तो उस समय बताइए कौन रहा होगा उनके बुद्धि में, दीक्षित महोदय के प्राचीनाचार्य ही रहे होंगे, क्योंकि उन्हीं के मत की अपेक्षा कुछ अधिकता है, इनमें कुछ नूतनता है, विशिष्टता है। अतः किमस्ति तेषामपेक्षते एव बुद्धौ आसन, है कि नहीं, वही प्राचीनाचार्य ही क्या थे, श्रीमान दीक्षित महोदय के बुद्धि में थे। तेव तदानीं बुद्धिस्थाः आसन्। तस्मात् किमस्ति, तस्मात् मुनित्रय तत्शब्दस्य अर्थः प्राचीनाचार्य। और फिर तेषां प्राचीना तदा तदुक्ति परिभाव इत्यस्य कः अर्थः भविष्यति, तेषां प्राचीनाचार्याणाम् उक्तयः वचनानि परिभाव्य इत्युक्ते तिरस्कृत्य, तदा परिभाव्य शब्दस्य अर्थः तिरस्कारः भविष्यति, तिरस्कारार्थः भविष्यति। अतः तदा अर्थः भवति तेषां प्राचीनाचार्याणाम् उक्तयः वचनानि परिभाव्य तिरस्कृत्य। तो परिभाव्य शब्द के भी हमने बताया था कि दो अर्थ है, तिरस्कृत और विचार। जब तत्शब्द इधर क्या रहेगा, पूर्व का परामर्शक रहेगा, मुनित्रय का बोधक होगा, तब अर्थ होगा, तब तत्शब्द का अर्थ रहेगा क्या, मुनित्रय, और परिभाव्य का अर्थ रहेगा विचार, तब पूरे का अर्थ होगा तेषां मुनित्रयाणाम उक्ति वचनानि उक्तयः वचनानि परिभाव्य विचार। यदा तत्शब्दः पूर्व बुद्धिस्थ परामर्शकः भवति, बुद्धि विषयत्वोपलक्षित वक्तृजिज्ञासित तत्तधर्मावच्छिन्ने शक्तिः भवति, तदा तत्शब्दस्य अर्थः प्राचीनाचार्यः इति भवन्ति। तेषां प्राचीनाचार्याणाम् उक्तयः वचनानि परिभाव्य इत्युक्ते तिरस्कृत, ये अर्थ होगा। अनेन व्याख्यानद्वयेन किम आगतम्, इस व्याख्यानद्वय से आया क्या, एकेन व्याख्यानेन समूलत्वं ध्वनितम्, अपरेण च अगतार्थत्वं सूचितम्, नूतनत्वं सूचितम् इति उभय व्याख्यानेन आगतं वर्तते। यदा व्याख्यानं क्रियते तेषां मुनित्रयाणाम् उक्तयः वचनानि परिभाव्य विचारे अनेन किम् आगच्छति, अनेन व्याख्याने किम् आगच्छति, निष्कर्षः सारः कः आगच्छति चेत् आगच्छति यत् किमस्ति, मुनित्रय मूलकः अयं ग्रन्थः वर्तते, अयं ग्रन्थः मुनित्रय मूलकः वर्तते। यतोहि मुनित्रयाणाम् उक्तयः वचनानि एव परिभाव्य विचारे सर्वं लिखितं वर्तते अत्र। अतः अस्मिन् ग्रन्थे ये विचाराः सन्ति तेषां समेषां विचाराणां मूले किमस्ति, मुनित्रयाणाम् उक्तयः वचनान्येव सन्ति, मूलानि सन्ति। तस्मात् मुनित्रय मूलकत्वम् आगतं, मुनित्रय समूलत्वम् आगतम्, अनेन प्रामाणिकत्वम् आगतम्। ये ग्रंथ क्या है, प्रामाणिक, क्योंकि मुनित्रय मूलक है। अतः ये इस व्याख्यान से आया, समूलत्वं ध्वनितं वर्तते, प्रामाणिकत्वं ध्वनितं वर्तते। अनेन व्याख्याने यदि एवं रीत्या व्याख्यानं क्रियते तेषां मुनित्रयाणाम् उक्तयः वचनानि परिभाव्य विचार, अनेन व्याख्यानेन प्रामाणिकत्वं समूलत्वं च ध्वनितं वर्तते। यदि च तेषां प्राचीनाचार्याणाम् उक्तयः वचनानि परिभाव्य तिरस्कृत इति एवं रीत्या व्याख्यानं क्रियते तदा अगतार्थत्वं ध्वनितं वर्तते। ये वैयाकरण सिद्धांत कौमुदी क्या है, जो प्राचीनाचार्य कृत जो क्या है प्रक्रिया कौमुदी है अथवा काशिका वृत्ति है, उनसे सबसे गतार्थ नहीं है, किंचित अपूर्वं लिखितं वर्तते। ये तो तेषां मतानामत्र खंडनं वर्तते। अखंडनं तदा कदा भविष्यति भो, खंडनं तु तदैव भविष्यति यदा किंचित अपूर्वं लिख्यते, कस्यचित् अपूर्वस्य उल्लेखः क्रियते, प्रतिपादनं क्रियते, तदैव खंडनं संभवति, नान्यथा।
तस्मात् अत्र ज्ञानं भवति नास्ति भो, अत्र अपूर्वं लिखितं वर्तते। तस्मात् यदि अपूर्वमेव लिखितं तर्हि पूर्वेण कथं गतार्थता भविष्यति, न भविष्यति। अतः अनेन व्याख्यानेन अगतार्थत्वम् आगच्छति, अगतार्थता भवति। अतः एवं रीत्या अत्र सारद्वयम् आगच्छति। यदि तथा व्याख्यानं क्रियते चेत् अगत समूलत्वम् आगच्छति, प्रामाणिकत्वं ध्वन्यते। यदि च भिन्न प्रकारेण व्याख्यानं क्रियते तदा तस्य अगतार्थत्वम् आगच्छति। इति एतच्च सर्वं शेखरादिषु ग्रन्थेषु उल्लिखितं वर्तते, प्रतिपादितं वर्तते। अस्तु, पुनः तावत् तदुक्तिः इत्यत्र तत्शब्दे आगच्छामः। तत्शब्दस्य एवं रीत्या अर्थद्वयः, तत्शब्दस्य मुनित्रयरूपः अर्थः अपि भवितुमर्हति, तत्शब्दस्य प्राचीनाचार्याः अपि भवितुमर्हति, प्राचीनाचार्याः अपि भवन्ति। अतः तत्शब्दस्य कथं भवन्ति इति मया उक्तं। पुनः तदुक्तिः इत्यत्र समासः वर्तते। कः समासः? तेषां विग्रहः कः भवति? तेषाम् उक्तयः तदुक्तयः इति। कः समासः? षष्ठी समासः। केन सूत्रेण? षष्ठीति सूत्रेण। कः अर्थः इति तस्य अर्थः तु मया पूर्वमेव प्रतिपादितः वर्तते। षष्ठ्यन्ताभिन्नं सुबन्तं समर्थेन सुबन्तेन सह वा समस्यते सजः तत्पुरुषः इत्येवं रीत्या तस्य सामान्योऽर्थः इति पूर्वमेव प्रतिपादितं वर्तते। अतः तेषाम् इत्यत्र षष्ठी वर्तते। तेषाम् इति तत् आम् इति किमस्ति? षष्ठ्यन्तं वर्तते। पुनः जिज्ञासा भवति, भो कथं तत् आम् इत्यत्र षष्ठी आगता वर्तते, तस्याः षष्ठ्याः कः अर्थः? तस्य अर्थः विज्ञातव्यः। सा षष्ठी केन सूत्रेण भवति इत्यपि ज्ञातव्या। तर्हि कथं षष्ठी केन भवति, षष्ठी कस्मिन् अर्थे आगच्छति इति सर्वं ज्ञातव्यं वर्तते। तर्हि षष्ठी तु कर्तिकर्मणोः कृति इति सूत्रेण आगतं वर्तते। कस्मिन् अर्थे? कर्तर्यर्थे। यतो हि तेषाम् इत्युक्ते मुनित्रयाणां गृह्णातु अथवा प्राचीनाचार्या इति गृह्णातु समस्या नास्ति। तत्र तेषाम् इत्युक्ते प्राचीनाचार्याणां प्राचीनाचार्यकर्तृक् उक्तयः वचनानि परिभाव्य। तत्र तदपदबोध्या ये सन्ति प्राचीनाचार्याः अथवा मुनित्रयः ते किं सन्ति? कर्तृत्वेन विवक्षिताः अर्थाः सन्ति। अतः तत्शब्दार्थः कर्तृत्वेन विवक्षितः अर्थः वर्तते। तस्मात् कर्ता वर्तते। अतः कर्तिकर्मणोः कृत् इति सूत्रेण कर्तरि अर्थे षष्ठी आगच्छति। कथमागच्छति? तर्हि तस्य सूत्रस्यापि अर्थः कः भवति इति मया बोधितः एव पूर्वं, यत् कृदन्ततदादिप्रयोगे सति कृत् प्रकृति उपस्थाप्य क्रियानिरूपिता अनुक्त कर्तृत्व कर्मत्वेतन्तर्त्वदर्थवाचकात् प्रातिपदिकात् कर्तरि कर्मणि च अर्थे षष्ठी भवतु इति भवताम् इति सूत्रस्य अर्थः भवति। तर्हि अत्र उक्तिः इत्यत्र कृदन्ततदादि, उक्तिः इति कृदन्ततदादिः वर्तते। उक्तिः इत्यत्र मया पूर्वमेव उक्तः। तत्र किमस्ति? भावेति प्रत्ययः भवति। अतः कर्तृरूपः अर्थः अपि अनुक्तः वर्तते, कर्मरूपः अर्थः अपि अनुक्तः वर्तते, भावार्थः उक्तः वर्तते। यतो हि नियमः वर्तते यस्मिन् अर्थे प्रत्ययः सो अर्थः उक्तः, उक्तो अर्थः अन्तर्भूतः, प्रातिपदिकार्थः सम्पन्नः। तस्मात् प्रातिपदिकार्थमात्रे प्रथमा भवति इति भाष्यादि ग्रन्थेषु बहुधा तत्र उल्लिखितं वर्तते, प्रपञ्चितं वर्तते। तस्मात् यस्मिन् अर्थे प्रत्ययः स्वार्थः उक्तः, अत्र क्तिन् प्रत्ययः स्त्रियामुक्तिनिति सूत्रेण यः विधीयमानः वर्तते स भावे अर्थे आगतः। अतः भावार्थः उक्तः वर्तते। अन्यश्च अर्थः कर्तृरूपः अर्थः, कर्मरूपश्च अर्थः अनुक्तः वर्तते। अतः कृदन्ततदादिप्रयोगे सति उक्तिः इति कृदन्ततदादिप्रयोगः वर्तते। तत्र कृत् इति तिन् प्रत्ययः,
तादृशकृत प्रत्यय प्रकृति का वर्तते वचिति तत् प्रकृति उपस्थाप्य या क्रिया परिभाषणादि क्रिया तादृश क्रिया निरूपिता अनुक्त कर्तृत्वार्थः मुनित्रय रूपः अर्थः अथवा प्राचीनाचार्य रूपः अर्थः तदर्थवाचकः कः वर्तते तदिति वर्तते। तस्मात् शब्दात् भवति कर्तरि अर्थे षष्ठी। अतः कर्तृकर्मणोः कृतीति सूत्रेण अत्र कर्तरि अर्थे षष्ठी वर्तते। पुनः जिज्ञासा भवति, भो अत्र कर्तृकर्मणोः कृति इति सूत्रेण अत्र षष्ठी वर्तते। अस्य सूत्रस्य व्यावर्तकं नियामकं च एकं सूत्रं वर्तते उभय प्राप्तौ कर्मणि इति। अस्य अर्थः वर्तते उभय प्राप्ति प्रयोजक कृदन्त तदादि प्रयोगे सति कर्मण्येव षष्ठी भवति इति। उभय प्राप्ति प्रयोजक कृदन्त तदादि प्रयोगे सति किं भवति कर्मणि एव षष्ठी भवति इति तस्य अर्थः भवति सामान्य रूपेण। तर्हि अत्र पश्यन्तु अनेन सूत्रेण कर्तृकर्मणोः कृति अस्य सूत्रस्य व्यावृत्तिः भवति। तर्हि अत्र पश्यन्तु किमस्ति अस्य उभय प्राप्तौ कर्मणि यत् सूत्रस्य प्रवृत्तिः भवितुम् अर्हति न वा। तर्हि उभय प्राप्ति प्रयोजक कृदन्त तदादि का वर्तते उक्तिः इति। यतोहि उक्तिः इत्यत्र किं वर्तते भावे तिन् प्रत्ययः वर्तते। अतः कर्मत्वरूपः अर्थः अपि अनुक्तः वर्तते कर्तृत्वरूपः अर्थः अपि अनुक्तः वर्तते। तस्मात् उभय प्राप्ति प्रयोजक कृदन्त तदादिः वर्तते। उभयोः प्राप्तिः वर्तते तादृश एवं अतः उभय प्राप्ति प्रयोजक कृदन्त तदादिः वर्तते उक्तिः इति। अतः तत्प्रयोगे किं भवति कर्मणि एव षष्ठी भवति। कर्मणि एव षष्ठी भवति, कर्तरि षष्ठी न भवति। अत्र तदुक्तिः इत्यत्र तेषाम् इत्यत्र तत्शब्दे तत्शब्दः कर्तृत्वार्थस्य प्रतिपादकः वर्तते। अतः तत्र कर्तरि षष्ठी न भविष्यति। कुत्र भविष्यति कर्मणि एव षष्ठी भविष्यति। कर्मत्वरूपार्थस्य प्रतिपादकः एव नास्ति, तस्मात् तत्र षष्ठी न भविष्यति। तस्मात् कथम् उच्यते भो कर्तृकर्मणोः कृति इति सूत्रेण अत्र कर्तरि षष्ठी वर्तते। षष्ठ्याः सत्वात् भवति च षष्ठी समासः। यतोहि षष्ठीरेव अत्र भवितुं न अर्हति कर्तृकर्मणोः कृति इत्यनेन। कथं तस्य व्यावर्तकं सूत्रं वर्तते उभय प्राप्तौ कर्मणि इति। तस्य यत्र प्रवृत्तिः भवति चेत् तेन किं भविष्यति उभय प्राप्त कर्तृकर्मणोः कृति यस्य व्यावृत्तिः भविष्यति। तस्मात् कर्मण्येव षष्ठी भवति। अत्र कर्म नास्ति तत् षष्ठी न भविष्यति। तस्मात् कथं षष्ठी कथं च समासः इति जिज्ञासायाम् उच्यते। नास्ति भो उभय प्राप्तौ कर्मणि अस्य सूत्रस्य प्रवृत्तिः कुत्र भवति इति विज्ञातव्यः। तस्य सूत्रस्य प्रवृत्तिः कुत्र भवति इति बोधव्या प्रथमम्। तर्हि तस्य सूत्रस्य प्रवृत्तिः तत्रैव भवति प्राप्तिग्रहण सामर्थ्यात् यत्र किं भवति उभयोः प्राप्तिः प्रयोगः भवति। यत्र उभयोः प्रयोगः भवति तत्रैव उभय प्राप्तौ कर्मणि। उभयोः इत्युक्ते कर्तृकर्मणोः उभयोः यत्र प्रयोगः भवति तत्रैव उभय प्राप्तौ कर्मणि अस्य प्रवृत्तिः भवति। अत्र किं नास्ति उभयोः प्रयोगः नास्ति। तदुक्तिः परिभाव्य इत्यत्र किमस्ति उभयोः प्रयोगः नास्ति। केवल कर्तृरूप तत्शब्द बोध्यायः कर्तः कर्तृरूपः अर्थः। अतः कर्तृरूपार्थस्य बोधकस्य शब्दस्यैव प्रयोगः वर्तते। कर्मरूपार्थबोधकस्य शब्दस्य प्रयोगः नास्ति। अतः अत्र उभय प्राप्तौ कर्मणि यस्य प्रवृत्तिः निषेधस्य प्रवृत्तिः नियामकस्य प्रवृत्तिः न भवति। यथा शब्दानुशासनं भवन्तः सर्वेपि जानन्त्येव शब्दानुशासनमिति वाक्यं वर्तते, भाष्यवचनं वर्तते।
अत्र समासः समस्तः प्रयोगः स्वीकृतः या प्रयुक्तः भगवता भाष्यकारेण शब्दानुशासनमिति। शब्दानुशासनमित्यत्र कः समासः? तर्हि शब्दानाम् अनुशासनं शब्दानुशासनमिति षष्ठी समासः वर्तते। अत्रापि किमस्ति? उभयप्राप्तौ कर्मणि कर्तिकर्मणो कृति सूत्रेण अनुशासनम् इत्यत्र करणे लुट् प्रत्ययः वर्तते। अतः अनुशासनं करणे लुटः सत्वात् कर्तृरूपार्थस्य कर्मरूपार्थस्य च अनुक्तत्वात् अत्र कर्तिकर्मणो कृति सूत्रेण अत्र किं भवति? कर्मणि षष्ठी भवति। शब्दानाम् इति कर्म वर्तते। आचार्याः इत्यादि पदं च कर्तृपदं वर्तते। अतः तत्र कर्मणि षष्ठी भवति। पुनः जिज्ञासा भवति, भो उभयप्राप्तौ कर्मणि अस्य प्रवृत्तिः अत्र कथं न भवति? तस्य चेत् प्रवृत्तिः भवति तर्हि कर्मण्येव षष्ठी भवति। कर्मणि षष्ठी तु भवति केन? कुत्र? शब्दानाम् इति। यतो कर्म वर्तते, कर्मबोधकः शब्दः वर्तते, तस्मात् कर्मणि अस्य षष्ठी तु भवति, किन्तु समासः न भविष्यति। यतो हि समास निषेध विषयकं सूत्रं वर्तते कर्मणि चैति। उभय प्राप्तौ कर्मणि सूत्रेण विधीयमाना या षष्ठी सा न समस्यते। तर्हि यत्र उभय प्राप्तौ कर्मणि इत्यनेन अत्र षष्ठी भविष्यति शब्दानाम् इत्यत्र। अतः किं भविष्यति? निषेधः भविष्यति, समासः न भविष्यति। तर्हि भाष्यकारेण यत् समस्तः प्रयोगः कृतः तत् सर्वम् असङ्गतं भविष्यति। तस्मात् ज्ञायते यत् किमस्ति? यत्र उभयोः प्रयोगः भवति तत्रैव किं भवति? उभय प्राप्तौ कर्मणि इति नियमस्य प्रवृत्तिः भवति। अत्र किं नास्ति? शब्दानुशासनम् इत्यत्रापि कर्तृपदस्य आचार्यपदस्य च प्रयोगः नास्ति। अतः अत्र न भवति उभय प्राप्तौ कर्मणि यस्य नियमस्य प्रवृत्तिः। एवमेव च तदुक्तिः परिभाव्य च इत्यत्रापि उभयस्य प्रयोगः नास्ति। कर्मरूपार्थस्य वाचकस्य प्रयोगः नास्ति, तस्मात् अत्र न भवति उभय प्राप्तौ कर्मणि इति नियामकशास्त्रस्य प्रवृत्तिः, नियमशास्त्रस्य प्रवृत्तिः। तस्मात् अत्र किं भवति? अतः कर्मणि एव षष्ठी इति नियमः न प्रवर्तते, तस्मात् भवति कर्तरि अर्थे षष्ठी। अतः कर्तिकर्मणो कृति इत्यनेन समासस्य षष्ठी इति सूत्रेण भवति। तेषाम् उक्तयः तदुक्तयः, तेषाम् उक्तयः तदुक्तयः, ताः तदुक्तिः इति कर्म भवति। तदुक्तिः इति कस्य वर्तते? द्वितीया विभक्तेः बहुवचनस्य रूपं वर्तते तदुक्तिः इति। तत्र नत्वं न भवति, यतो स्त्रीलिङ्गः वर्तते। तस्मात् छसो नः पुंसि इत्युक्ते पुंस्येव किं भवति? नत्वं भवति। तस्मात् तत्र नत्वं न भवति, अतः तदुक्तिः इति भवति। तदुक्तिः इति कुत्र वर्तते? द्वितीया विभक्तेः बहुवचनस्य रूपं वर्तते। तदुक्तिः इति कर्म वर्तते, अतएव द्वितीया विभक्तिः कर्म वर्तते। का क्रिया वर्तते? यत् क्रिया निरूपितमत्र कर्मत्वं तिष्ठति। तर्हि परिभाव्य इत्यत्र परिभाव्य पदोपस्थाप्य या क्रिया विचार्य अथवा तिरस्कार तादृश क्रिया निरूपिता अनुक्त कर्मत्वदर्थवाचकः तदुक्ति इति वर्तते, तस्मात् भवति तदुक्ति इति वर्तते, तस्मात् भवति कर्मत्वं भवति, द्वितीया च भवति, तदुक्तिः इति भवति। अस्तु, सः पुनः विचारः भविष्यति परिभाव्य शब्दस्य अर्थद्वयं कथं भवति। एवमेव च तदुक्तिः कथं कर्म वर्तते, का क्रिया वर्तते, अग्रे च सर्वं विचाराः भविष्यन्ति। अत्र अद्य एतावदेव उक्त्वा अहं विरमामि। सर्वेभ्यो नमो नमः। हरि ओम। जय श्री।